हरि ओं मित्राणि, अद्य अहं तथा अस्माकं मणिकण्ठः संस्कृतमणिः मिलित्वा ईश्वरगिरिं प्रति आगताः स्मः। अत्र मार्गः द्रष्टुं शक्यः। बहु अधस्तात् वयम् उपरि आगताः। प्रातः अस्माकम् लघु चलनचित्रकरणस्य चिन्तनम् अस्ति, अतः तदर्थं स्थानानि द्रष्टुम् आगताः। अस्माकं लघुचलनचित्रस्य निर्देशकः अस्ति अस्माकं मणिकण्ठमहोदयः। अतः इदानीं स्थानस्य निर्देशनं जायमानमस्ति, कुत्र कर्तव्यं कुत्र इति। एतावत्पर्यन्तं कति स्थानानि प्राप्तानि? एतावत्पर्यन्तम् एकमपि न प्राप्तम्, इदानीं प्राप्तव्यमस्ति, गन्तव्यमस्ति। अत्र सुन्दरं दृश्यं द्रष्टुं शक्यते। पृष्ठतः हरिद्मयं क्षेत्रमस्ति, तथैव दुर्गवत् भित्तिः अस्ति, तदपि द्रष्टुं शक्यते। अतः सुन्दरं भवति लघुचलनचित्रार्थम् अत्र वयम् आगताः स्मः। यथा अनेन उक्तमासीत् तत्र मञ्जु अस्ति, नाम हिब्बनि इति। अद्य अत्रापि अस्ति दूरे धूमिका इति उच्यते, धूमिका उक्तवान् अस्ति। आसम् अहं मम प्राचीन ब्लाग् मध्ये।